पुण्याहवाचनं तैत्तिरीयसंहिताकाण्डं पञ्चम प्रपाठक षष्ठ अनुवाक प्रथम तैत्तिरीयब्राह्मणम् अष्टकं प्रथम प्रश्न चतुर्थ अनुवाक अष्टम। ॐ हिरण्यवर्णाश्चयः पावकायासु जातः कश्यपो यस्विन्द्रः अग्निं या गर्भं दधिरे विरूपास्तान आपश्यगस्यो न भवन्तु। या सागं राजा वरुणो याति मध्ये सत्यानृते अवपश्यं जनानां मधुश्च्युतशुचयो याः पावकास्तान आपशगस्यो न भवन्तु। या सा आं देवा दिवि कृण्वन्ति भक्षं या अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपशगस्यो न भवन्तु। शिवेन मा चक्षुषा पश्यतापशिवया तनुवोपस्पृशत त्वचं मे। सर्वागं अग्निगं रप्सु सदो हुवे वो मयि वर्चो बलमोजो निधत्त। पवमानस्सुवर्जनः पवित्रेण विचर्षणिः यः पोतास पुनातु मा। पुनन्तु मा देवजनाः पुनन्तु मनबोधिया पुनन्तु विश्व आयवः। जातवेदः पवित्रवत् पवित्रेण पुनाहिमा। शुक्रेण देवदीद्यत अग्ने क्रत्वा क्रतुगुंरनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्म तेन पुनीमहे। उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सद्धमाद्येषु वयग्स्याम पतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु। वातः प्राणेने शिरो मयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीतां बृहद्भिः सवितस्तृभिः वर्षिष्ठैर्देवमन्वभिः अग्ने दक्षैः पुनाहिमा। येन देवा अपुनत येनापो दिव्यङ्कशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे। यः पावमानिरध्येति ऋषिभिः सम्भृतगं रसं सर्वगं स पूतमश्नाति स्वदितं मातरिश्वना। पावमानिर्यो अध्येति ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे। क्षीरगं सर्पिर्मधुदकं पावमाने स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानेर्दिशन्तु नः। इमं लोकमथो अमुं कामान् समर्धयन्तु नः। देवीर्देवैः समाभृताः पावमाने स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं। येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे। इन्द्रस्सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः। ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः।